नमस्कार, स्वागतमत्र भवताम सर्वेषां अस्मिन् संस्कृतौ वार्ता प्रसारणे। अहमस्मि सुनील जोशी। सम्प्रति अद्यतन वार्ताः। दक्षिण अफ्रीकायाः प्राक्तनो राष्ट्रपतिः नेल्सन मंडेलाः दिवंगतः। असौ 95 वर्षीयः अवर्तत। तदीयं नाम जगतो महत्तमेषु राजनेतृणामसु अन्यतमत्वेन परिगण्यते। श्री मंडेलाः दक्षिण अफ्रीकायां रंगभेदी प्रशासनस्य स्थाने एकस्य लोकतांत्रिकस्य बहुजातीयस्य च प्रशासनस्य प्रतिष्ठापनाये दीर्घकालिकं संघर्षं व्यधात्। असौ गतशताब्द्याः 93 वर्षे नोबेल शांति पुरस्कारेण सभादितोभूत्। अत्रांतरे दिवंगत नेत्रे नेल्सन मंडेला वर्याय विश्वनेत्रीभिः श्रद्धांजलि समर्पणं समारब्धमस्ति। अमेरिकीयो राष्ट्रपतिः बराक ओबामाः श्री मंडेलां जगतः सर्वाधिकं प्रभावशाली नेतारं विनम्रता भद्रतयोः प्रतिमूर्तिं च अवर्णयत्। एवमेव ब्रिटेन देशीय प्रधानमन्त्रिणा डेविड कैमरून नेन अपि श्री मंडेलाः भूरिशो अभिनन्दितः। तदीयं देहावसानं च अनुशोचितम्। केन्द्रीय मंत्रिमंडलेन तेलंगाना राज्यस्य संगठन संबंधिनो विधेयकस्य प्राग्रूपम् अनुमोदितम्। राज्येस्मिन् हैदराबाद समेताः 10 जनपदाः समाविशन्ति। विगत दिवसेषु तेलंगाना राज्ये असमाविष्टयोः अनंतपुर कूरनूल जनपदयोः समावेश विषये प्रायशः सर्वैः नेतृभिः विरोधः प्रदर्श्यते स्म। प्रधानमंत्री डॉक्टर मनमोहन सिंह सकलानि राजनैतिक दलानि अध्यार्थयत् यत् संसदः आगामिनि शीतकालिके सत्रे प्रस्तोष्यमाणानि महत्वाधायि विधेयकानि अधिकृत्य सहयोगो विधेयः। तेन वार्ताहरैः साकं यः सम्भाषणक्रमे संसदि महिला रक्षण विधेयकस्य अभ्युपगमार्थं समेषां दलानां सहयोगः प्रार्थितः। गृहमंत्री सुशील कुमार शिंदे अवदत् यत् सांप्रदायिक हिंसावरोधाय राज्य प्रशासनानि उत्तरदायित्वयुतानि विधातुं केन्द्रेण परिकल्पितं सांप्रदायिकं हिंसावरोधि विधेयकं प्रवर्तमाने शीतसत्रे एव संसदः समक्षं समुपस्थाशयिष्यते। अपरतो नरेन्द्र मोदिना प्रधानमन्त्रिणं डॉक्टर मनमोहन सिंहं प्रतिपत्रं विलिख्य एतद् विषयकं राज्यानां विषयसूच्यां केन्द्रस्य हस्तक्षेपत्वेन समाक्षिप्तम्। इतरैः अपि राजनीतिकदलैः विधेयकमिदं अधिकृत्य विरोधो विधीयते। एकया प्रशिक्षु अधिवक्त्रिया साकं अप्रियाचरण प्रसंगे न्यायाधीशं गांगुलीं विरुध्य आरोपं अन्वीक्ष्य माणया समित्या समुदीर्यते यत् आरोपे अस्मिन् आपाततः सत्यता प्रतीयते। एषा अन्वीक्षण समितिः प्रधान न्यायाधीशेन पी सदाशिवं महाभागेन संघटिता आसीत्। दक्षिणाफ्रीकां विरुध्य गतरात्रौ सम्मुखीकृते प्रथमे एकदिवसीये क्रिकेट द्वन्द्वे भारतेन लज्जास्पदं पराजयः प्राप्तः। आतिथेयेन दक्षिणाफ्रीकादलेन आद्यपाल्यां चतुर्णां क्रीडकानां क्षतिपुरस्सरम् अर्जितानां 58-300 धावनांकानां प्रत्युत्तरे भारतस्य सर्वै धुरन्धराः केवलं 17-200 धावनांकान् एव अर्जित्वा विश्रामालयं प्रयाताः। एकसप्ततेः धावनांकानाम अर्जयिता केवलो दलनायको महेन्द्र सिंह धोनी ही विपक्षी दलस्य समक्षं सामर्थ्य प्रदर्शने सफलो दृष्टः। अनेन सहैव सम्पन्नता माप्नोति संस्कृतो वार्ता प्रसारण मेतत्। श्वः नूतनाः वार्ताः समुपादाय पुनरागमिष्यामः। भवेत्तावच्छुभं मंगलम्।